सारपरमां आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीं अभयदां जाड्यांधकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वंदे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। अथ अदादिगणः। अस्य गणस्य आदिः अदधातुः, अदभक्षणे, तस्मादयम् अदादिगणः इत्युच्यते। प्रथमः धातुर्वर्तते अदभक्षणे, अदभक्षणे। अस्य स्वरः उदात्तेत्, अद दकारादुपरि वर्तमानः अकारः इत्संज्ञकः। भक्षणे भक्षणार्थे अयं धातुः प्रयुज्यते। अत्ति अन्नम्, अत्ति एवम् अद भक्षणार्थे प्रयुज्यते। तयोरन्यः पिप्पलं स्वाद्वत्ति इति मुण्डके मुण्डकोपनिषदि वर्तते। तयोरन्यः द्वयोः सुपर्णयोः अन्यः नाम एकः, स्वादु अस्वादु च पिप्पलम् अत्ति, अनश्नन्नन्योऽभिचाकशीति अन्यः अनश्नन् अभिचाकशीति तिष्ठते आस्ते इत्यर्थः तिष्ठति इति। अदभक्षणे अदिप्रभृतिभ्यः शपः, शपः नंबर 2472 लुक् इत्यनुवर्तते। अदिप्रभृतिभ्यः शपः लुक्, अदिप्रभृतिभ्यः इति पञ्चम्यन्तं, शपः इति षष्ठ्यन्तं, लुक् इति प्रथमान्तम्। अनुदात्तः अनुदात्तेत् इति मन्ये, सम्यक् पश्यतु। सम्यक् सम्यक्, ओके, करेक्ट् करेक्ट्। अनुदात्त उदात्तेत् अदिप्रभृतिभ्यः शपः लुक् स्यात्। तस्य टिप्पणी वर्तते, अदादिभ्यः परस्य शपो लुक् स्यादित्यर्थः। अदिप्रभृतिभ्यः नाम अदादिभ्यः इत्यर्थः। अदि अदधातुः इक् प्रत्ययः, इक् निर्देशः, इक्ष्टिपो धातुनिर्देशे इति वर्तते। अत्र इक् निर्देशः, अद् प्लस् इ, इक् अदि अदिः
अदिहि अदि अदयः एवं भवेत्। अदिहि प्रभृतिहि येषां ते अदिप्रभृतयः धातवः। प्रभृतिहि नाम आदिहि इत्यर्थः। अदिप्रभृतिभ्यः शपः लुक् शपः स्थाने लुक् स्यात्। लुक् नाम कश्चन लोपः, प्रत्ययस्य लुक्ष्टुलोपः इत्यस्ति। अत्र लुक् लोपो भवेत्, लुक् संज्ञकः लोपः भवेत्। तस्य प्रयोजनं किमिति चेत्, प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं वर्तते, तस्य अपवादः न लुमताङ्गस्य इति। अस्य यदि लोपः इति उच्यते तदा प्रत्ययलोपे प्रत्ययलक्षणम् इति कदाचित् प्रत्ययम् आश्रित्य, प्रत्ययं निमित्तीकृत्य गुणवृद्धि वा अन्यत् किञ्चित् वा स्यात्। कदाचित् गुणः स्यात् सार्वधातुक अर्धधातुकयोः इति शप्रत्ययम् आश्रित्य, कदाचित् वृद्धिः स्यात् अत उपधायाः अचोण्यणिति इति तु न भवेत्। एवं गुणः वा वृद्धिर्वा स्यात्, पुगन्तलघुपधस्य इति कदाचित् स्यात्। लुक् इति लुक्संज्ञकस्य लोपस्य विहितत्वात् प्रत्ययम् आश्रित्य किञ्चित् अङ्गकार्यं न भवति। तदेव लुक् इति विधानस्य प्रयोजनम्। अदिप्रभृतिभ्यः शपः लुक्। अद् अस्य उदात्तेत्वात् अस्य परस्मैपदित्वं भवति। आत्मनेपदनिमित्तहीनं वर्तते धातुः। आत्मनेपदस्य निमित्तं किञ्चित् नास्ति, तस्मात् परस्मैपदं धातुः परस्मैपदी वर्तते, धातोः परस्मैपदं भवेत्। अद् लट् प्रथमतः लट् लकारः विचार्यते। अद् लटः स्थाने तिप् तिप् इति सार्वधातुकं कर्तरि वर्तते। अधुना तु सर्वं कर्तरि एव विचार्यते, भावे कर्मणि च अधुना न विचार्यते। कदा विचार्यते इत्यहं न जानामि। सार्वधातुके कर्तरि शप्, कर्तरि शप्। अद् शप् ति अदिप्रभृतिभ्यः शपः। अद् ति अदति अत्र खर् वर्तते, खरि च झल् झल् वर्णस्य खरि परे चर् आदेशो भवेत्। अत् अत् ति
नकारस्य स्थाने तकारादेशः अत्ति अत्ति अत्तः इति भवेत् अत्तः सरलम् अत्तः झि किं भवेत् झोन्तः अन्त आदेशो भवेत् अन्ति इति भवेत् अद् अन्ति अदन्ति इति भवेत् अत्ति अत्तः अदन्ति मध्यमपुरुषे अद् सि सिप् अद् सि खरीचा अत्सि तस् अत्तः सरलम् अत्त न न न न सिप्तस्थ अत्थः अत्थः इति भवेत् अत्थः अत्थ अत्थः अद् थस् अत्थः इति भवेत् अद् थ अत्थ अद्मि अद् मिप् अद्मि इति भवेत् अद्मि अद्वः अद्मः तत्र खरीचा इति न भवेत् खर् नास्ति अत्ति अत्तः अदन्ति अत्सि अत्थः अत्थ अद्मि अद्वः अद्मः अधुना लिट् लकारः लिटि विकल्पेन अदधातोः घसल आदेशो भवति लिट्यन्यतरस्याम् इति लिटि अन्यतरस्याम् अन्यतरस्याम् इति सप्तम्यन्तं नंबर 2440 अदः घसल घसल अर्धधातुके इति अनुवर्तते किम् लिटि लिटि इति वर्तते तस्माद् अर्धधातुके इति न अपेक्षितमत्र अदः स्थाने घसल आदेशः लिटि परे अन्यतरस्यां स्थितौ अन्यतरस्यां स्थितौ नाम विकल्पेन इत्यर्थः वा इत्यर्थः अधः स्थाने घसल आदेशो भवति घसल इत्यत्र लकारः इत् लदित् लदित् लकारः इत् अत्र लृकारः इति न वक्तव्यं लकारः लकारः इत् लृ इति अन्यत् लृ इति अन्यत् लकारः ऋकारः अयं
घसल आदेशः भवेत्। घसल इति तत्र घकारः वर्तते, अकारः वर्तते, सकारः वर्तते, त्रयः अचः वर्तन्ते, तस्मात् अनेकाच्। अनेकाल् अनेकाल् त्रयः अलः नाम त्रयः वर्णाः वर्तन्ते, तस्मात् अनेकाल्षित् सर्वस्य इति सर्वस्यापि अदधातोः स्थाने अयम् आदेशो भवति। अस्य घकारादुपरि वर्तमानस्य अकारस्य अनुदात्तत्वम् अपि अवगन्तव्यम् अस्माभिः। अस्य अनुदात्तत्वात् अनित्वं भवेत्। अस्य अनित्वं स्यात्। लिट्यन्यतरस्याम् अदो घसल वास्यात्। लिटी अत्र पुस्तके घसलृ इति दृश्यते, किन्तु ल इति तत्र भेदः करणीयो वर्तते। ये तत्र लिखन्ति, सङ्गणके लिखन्ति, ते प्रायः न भेदं न जानन्ति, तस्मादेवं लिखन्ति ते। किन्तु अस्माभिः अवगन्तव्यं कुत्र लृ इति वर्तते, कुत्र ल इति वर्तते इति। यथा कदाचित् ललितसहस्रनामेपि भवद्भिः दृश्यते क्लृप् क्लृप्तब्रह्माण्डमण्डला, तत्र बहवो जनाः क्लृप्त इति लकारः ऋकारश्च लिख्यते, किन्तु तन्न सम्यक्, क्लृप्त लकारः। अदो घसल वास्यालिटी, अदः घसल वा स्यात् लिटि, स्यात् लिटि इत्यत्र तोर्लि तवर्गस्य लकारे परे परसवर्णादेशो भवति। अद लिट् लिट् लिटः स्थाने न, अधुना लिटि परे अधः घसल् आदेशः। लिट्यन्यतरस्याम् लिट्यन्यतरस्यामिति अधः स्थाने घसल् आदेशः। घस् लिट् लिटः स्थाने नल् अधुना किं भवेत्? द्वित्वं भवेत्, द्वित्वं भवेत्। किं सूत्रं? लिटिधातोरनभ्यासस्य लिटिधातोरनभ्यासस्य इति द्वित्वं। घस् घस् अ, अधुना अत्र सकारस्य लोपो भवति हलादिशेषः इति। घकारः कवर्गे वर्तते, कवर्गः, तत्र कुहोश्चुः इति घकारस्य चवर्गादेशो भवेत्। चवर्गः कः भवेत्? झ झ घस् अ इति भवेत्। अधुना किं भवेत्? अभ्यासे चर् च इति घकारस्य जकारादेशो भवेत्, जकारादेशो भवेत्।
झस एवं भवे। अधुना अत्र नित् प्रत्ययः वर्तते, तस्मात् अत उपधायाः इति उपधायाः किं भवेत्? वृद्धिः। जघास अतुस् अस्य कित्त्वं वर्तते, असंयोगा लिट् कित् इति कित् भवति। अधुना द्वित्वं घस् घस् अतुस् अस्य अभ्यासकार्याणि घस् इत्यस्य जकारः भवति, जकारः अकारश्च जघस् अतुस्। अधुना किं स्यात्? पूर्वं किञ्चित् सूत्रम् अस्माभिर्दृष्टम्, गम हन जन खन घसां लोपः कङित्यनङि इति सूत्रं वर्तते। गम हन जन खन घसां लोपः कङित्यनङि, तस्य अर्थं पठतु। एषां लोपः अजादौ लोपः अजादौ इति न त्वङि किङिति न तु अङि एषाम् उपधायाः लोपो भवति। एषां नाम गमहन जनखन घस् घसां घस् अपि गृहीतो वर्तते तत्र। एषाम् उपधायाः लोपः भवेत् कदा? किङिति अजादौ किङिति परे अजादि कित्, अत्र अजादि कित् वर्तते, अजादिः कित् प्रत्ययः, तस्मात् उपधायाः लोपो भवेत्। अत्र अजादिः कित् अङ् न, अजादिः कित्वा ङित्वा अङ् चेत् न भवेत्, अयम् अङ् प्रत्ययः न अतुस्, तस्मात् उपधालोपः अत्र भवति। जघ् स अतुस् अत्र घकारः वर्तते, खरीच इति घकारस्य स्थाने ककारादेशः भवेत्, क चर् चर्वर्णः। ज स अतुस् इति भवेत्, जक्स् अतुस् आदेशः नास्ति तत्र, आदेशसकारः नास्ति। कारस्य मूर्धन्यादेशार्थम् अन्यत् सूत्रमपेक्षितम्, आदेशप्रत्यययोः इति तस्य षत्वं न भवेत्। किमर्थं न भवेत्? अयं सकारः आदेशसकारः न, तत्र आदेशः नास्ति, घस् इति आदेशः किन्तु सकारः न आदेशः। कदाचित् यदा सकारः आदेशः वर्तते तदा भवेत्, किन्तु अयं सकारः न आदेशः नापि प्रत्ययावयवः। तत्र आदेशप्रत्ययोः इत्यस्य व्याख्यां पठतु, किं लिखितं वर्तते।
आदेश सकार प्रत्ययावयवश्च यः सकारः आदेशस्य अवयवः इति नास्ति तत्र यदि आदेशस्य अवयवभूतः सकारः इति तत्र वर्तते चेत् अत्र भवितुम् अर्हति मूर्धन्यादेशः मूर्धनि आदेशः इति मूर्धन्यं मूर्धन्यः वर्णः मूर्धन्यः आदेशो भवति मूर्धन्यस्य आदेशः मूर्धन्यः आदेशः मूर्धन्यादेश इति समासः मूर्धन्यः एव आदेशः इति कर्मधारयः मूर्धन्यादेशः मूर्धनि आदेशः नाम शिरसि आदेशः इति स्यात् मूर्धन्यो वर्णः आदेशो भवति अत्र तत्र आदेशः इत्यस्ति आदेशावयवः इति नास्ति तदेव वक्तव्यमस्ति अधुना पश्यतु आदेशः सकारः न तु आदेश अवयवः सकारः किन्तु प्रत्ययावयवः सकारः इत्यस्ति आदेशावयवः सकारः इति तत्र नास्ति तस्माद् आदेशप्रत्ययोः इति अस्य मूर्धन्यादेशो न भवेत् अवगम्यते खलु तस्माद् अन्यत् सूत्रम् अपेक्षितम् शासि वसि घसीनाञ्च अनुवृत्तिः सः सः मूर्धन्यः कदा भवेत् इन्कोः एतावत् पर्याप्तमिति मन्ये वसि घसीनाञ्च सः नाम सकारस्य इन्कोः परस्य सकारस्य एवं करणीयः इन्कोः परस्य पञ्चम्यन्तम् इन्कोः इति पञ्चम्यन्तम् सः स्थाने मूर्धन्यः आदेशः इन्कोः परस्य शासि वसि घसीनां यः सकारः शासि वसि घसीनाम् अवयवभूतः एतेषां त्रयाणां धातूनाम् अवयवभूतो यः सकारः तस्य मूर्धन्यादेशो भवति इति शासि वसि घसीनाञ्च इन्कुभ्यां परस्य एषां सस्य शः स्यात् इन्कुभ्यां परस्य इन्कुभ्यां परस्य नाम इन् इन् इति प्रत्याहारः
इ उ र ल ए ओ ऐ औ ह य व र ल एते सर्वेपि इण् प्रत्याहारे गृहीताः भवन्ति। कु नाम कवर्गः। एतेभ्यः परस्य इन्कुभ्यां परस्य एषाम् एषां नाम शासि वसि घसीनां शासि इति शास धातुः शास अनुशिष्टौ धातुः इक् निर्देशः वसि वस निवासे धातुः इक् निर्देशः घसि इति घसल एतेषां सकारस्य स्थाने शः मूर्धन्यः शः सूत्रे अनुवृत्तौ तु मूर्धन्यं मूर्धन्यः इति वर्तते मूर्धन्यः नाम सः शः एव अत्र सकारस्य स्थाने के मूर्धन्यः वर्णः मूर्धन्याः वर्णाः के न अन्यत्र वर्णेषु मध्ये मूर्धन्याः वर्णाः के ऋटुरषाणां मूर्धा ऋवर्णः टु टवर्गः रेफः शकारः एते मूर्धन्यः वर्णाः तेषां स्थानं मूर्धन्यं मूर्धा तेषां स्थानं मूर्धा पूर्वमेव मूर्धन्यादेशो भवेत् तत्र अष्टाध्याय्यां चर्त्वं कदा वर्तते परं वर्तते तस्मात् चर्त्वात् पूर्वमेव मूर्धन्यादेशो भवेत् तत्र एवमेव स्यात् ज जघ् स तुस् इत्यस्ति जघ् स तुस् इत्यस्ति अत्र कवर्गः वर्तते सकारः घस् घस् इत्यस्य घसि धातोः सकारः वर्तते तस्मात् शासि वसि घसीनां च इति जघ् श शतुः जघ्षतुः इति भवेत् अधुना चर्त्वं अनयोः मेलनं क्रियते चेत् जक्षतुस् अवसानः ससजुषोरुः खरवसानयोर्विसर्जनीयः जघास जक्षतुः जक्षुः जघास जक्षतुः जक्षुः थल् जक्ष न जघ जघस् एतावत्पर्यन्तं तु सर्वं समानं जघस् थल् इति वर्तते अधुना थलः इट् भवेद्वा न वा इति चेत् धातोः अनित्वं वर्तते घस् इत्यस्य घसल इत्यस्य अनि तस्य अनुदात्तत्वं वर्तते अनुदा एका च उपदेशे अनुदात्तादिति घस् इति अनिट्
घस इत्य इत्य इत्यस्मात् इट न भवेत् एकाच उपदेशे अनुदात्ता इति परम क्रादिनियमात् क्रादिनियमे घसल इति न गृहीतो वर्तते तस्मात् लिटि इत्वं भवेत् लिटि अस्य इट् भवेत् लिटि अस्मात् इट् भवेत् लिटि इट भवेत् किंतु थली किम भवेत् थलः तत्र यदि अयम तासी अनिट तरहि थली अपि विकल्पेन अनिट भवेत् यदि तासी अनिट भवेत् तरहि थली अपि पाणिनि मतेन अनिट भवेत् उपदेशे अत्वतः इति न तो भारद्वाज मतेन भारद्वाज मतेन तो इट भवत्येव अत्र अस्य रुदन्तत्वं नास्ति तस्मात् भारद्वाज मतेन इट भवेदेव थली किंतु भारद्वाज मतेन न पाणिनि मतेन यदि अयम तासी अनिट तासी यदि नित्यम अनिट तर्हि अयम थली अपि अनिट भवेत् किंतु तासी अयम अनिट भवति वा इति चेत् अस्य अदधातोः तासि परे घसल आदेशः एव नास्ति तस्मात् घस् इत्यस्मात् परः तास् न भवत्येव तस्मात् तासि अनिट् भवति इति वक्तुं न शक्यते यदि तास् भवेत् तदैव तासि अनिट् भवेद्वा इट् भवेद्वा इति विचारयितुं शक्यते किन्तु अस्मात् परः तास् प्रत्ययः भवेत् न भवत्येव अयं तु लिटि एव लिटि लुङि च आदेशो भवति यदि तास् कदा भवति लुटि भवति स्यतासि लृलुटोः यदि लुट् वर्तते लुटि एव तास् भवति किन्तु लुटि घसल आदेशो न भवति तस्मात् घसल इत्यस्मात् परः तास् भवितुं नार्हति तस्मात् तासि नित्यम् अनिट् इति वक्तुं न शक्यते तस्मात् तासि अनिट् चेत् थली अनिट् भवेत् इति न सङ्गच्छते तस्मात् अस्य अनित्वं नास्ति पाणिनिमतेन अनित्वं साधयितुं न शक्यते तस्मात् नित्यम् इड् भवेदेव अत्र विकल्पः नास्ति एकमेव रूपं भवेत् क्रादिनियमात् इट् क्रादिनियम नियमः एव पर्याप्तः क्रादिनियमात् इट् जघसिथ इति भवेत् जघसिथ तत्र पुस्तके पश्यतु अत्र किञ्चित् लिखितं नास्ति जघसिथ जक्षथुः जक्ष एतत्तु सरलं जक्षथुः जक्ष अत्र थली थलः कित्वं नास्ति तस्माद् उपधालोपः न भवेत् तस्य कित्वं नास्ति थल् इत्यस्य कित्वं नास्ति किमर्थं तस्य पित्वात् अपित् लिट् एव कित् भवेत् किन्तु अतु अथुस् उत् उस् एतयोः न अथुस् अ मध्यमपुरुषद्विवचनबहुवचनप्रत्ययोः कित्वं वर्तते तस्मात् उपधालोपः भवेत् गमः न जनख न घसां लोपः कङित्यनङि इति उपधालोपो भवेत्
तस्मात् जक्षथुः जक्ष इति। उत्तमपुरुषे एकवचनस्य तस्यापि कित्वं नास्ति, कित्वाभावात् उपधालोपो न भवेत्, किन्तु विकल्पेन णित्वं भवेत्, तस्मात् रूपद्वयं स्यात्। किं रूपद्वयं? जघास जघस इति। णित्वपक्षे जघास, णित्वाभावपक्षे जघस इति। जक्षिव जक्षिम, तत्रापि इट् भवेत्, क्रादिनियमात् इट् भवेत्, जक्षिव जक्षिम इति। एवं घसल आदेशपक्षे, घसल आदेशः एव अन्यतरस्याम् इत्यस्माभिर्दृष्टम्। लिटि अन्यतरस्यां घसल, लिट्यन्यतरस्यां। तस्मात् घस् अभावपक्षे किं भवेत् इति द्रष्टव्यम्। लिट् नल् अस्य द्वित्वं भवेत्, अद् अद् नल् इति, नल् इत्यस्य अकारः एव। अत्र हलादिशेषः इति अ एव अवशिष्यते। अधुना किं भवेत्? न, अत्र अकारस्य स्थाने किञ्चित् भवेत्, अत आदेः इत्यस्ति। किं पठतु तत्र? अत आदेः इति सूत्रं वर्तते। अत आदेः किं लिखितम्? अभ्यासस्य आदेः अतः दीर्घः भवेत्। पठतु अत आदेः। अभ्यासस्य आदेः अतः दीर्घः स्यात् इति। अद् अत्र सवर्णदीर्घः भवेत्। आद इति भवेत्। आद, आदतुः, आदुः। तथा न भवेत्, पर्जन्यवल्लक्षणप्रवृत्तिः। सूत्रस्य प्रवृत्तिः यदा भवति तदा करणीयमेव। सूत्रं विनापि प्रायः कदाचित् रूपं सिद्ध्येत्, किन्तु तद् तथापि यदा सूत्रं प्रवर्तते तस्य प्रवृत्तिः भवेदेव। पर्जन्यवल्लक्षणप्रवृत्तिः इत्युच्यते। यथा वृष्टिः यदा भवति तदा कुत्र वृष्टेः अपेक्षा वर्तते, कुत्र अपेक्षा नास्ति इति न दृश्यते। यदा यत्र वृष्टेः अपेक्षा वर्तते, यत्र जलस्य अपेक्षा नास्ति, सर्वत्र जलं पतति। तथैव लक्षणस्य प्रवृत्तिरपि यदा लक्षणस्य प्रवृत्तेः निमित्तं वर्तते तदा लक्षणस्य प्रवृत्तिः भवेदेव। तत्र प्रायः न अपेक्षितं लक्षणं विनापि। लक्षणं नाम सूत्रमित्यर्थः। सूत्रं विनापि कदाचित् रूपस्य सिद्धिः स्यात्, किन्तु तथैव तदेव निमित्तम् अन्यत्र यदा वर्तते तत्र लक्षणं विना सूत्रस्य सिद्धिः, रूपस्य सिद्धिः न स्यात्। तदर्थं लक्षणं कृतं वर्तते। तस्मात् अत्रापि यद्यपि लक्षणस्य प्रयोजनं नास्ति, रूपे प्रयोजनं न दृश्यते, तथापि लक्षणं प्रवर्तेत एव। अवगम्यते वा न वा इति न जाने।
इति अस्यापि वृद्धिः भवेत्। अत उपधायाः इत्यस्यापि वृद्धिर्भवेत्। आ आद अ इति स्यात्। अत्र वि किञ्चित् विचारं कुर्मः अत्र यदि एकः आकारः भवति चेत् रूपं सिद्ध्यति, अनयोः द्वयोः यदि एकः आकारः वर्तते, एकः दीर्घः वर्तते चेत् अत्र रूपं सिद्ध्येत्। किन्तु यदि उभावपि ह्रस्वौ स्तः तदा किं भवेत्? रूपं न सिद्ध्येत्, तत् किमर्थमिति चेत् अतो गुणे इति सूत्रं वर्तते। अतो गुणे इति सूत्रं पठतु। अतो गुणे इति तस्माद् अनिष्टम् अद इति अनिष्टं रूपं सिद्ध्येत् तत्र। सवर्णदीर्घः अकस्सवर्णे दीर्घः अपदान्तादतः गुणे परे पररूपम् एकादेशः। अत्र अपदान्तः अकारः वर्तते, गुणः अपि वर्तते, अयमकारः गुणः। अपदान्तादकारात् गुणे परे पररूपम् एकादेशः स्यात्। तत्र यदि एकस्य दीर्घता नास्ति तर्हि अयम् इदं रूपं न सिद्ध्येत्। किन्तु अत्र अनयोः एकं सूत्रं पर्याप्तं भवति रूपस्य सिद्ध्यर्थम्। अत आदेः वा अत उपधायाः वा उभयोः एकं सूत्रं पर्याप्तं स्यात्, तदा सवर्णदीर्घो भवेत्, आद इति सिद्ध्येत्। किन्तु यदि अनयोः एकं सूत्रं नास्ति चेत् अन्यत्र कुत्रापि अनिष्टं रूपं स्यात्। तस्मात् पाणिनिना इदं सूत्रं कृतं विरचितम्। अवगम्यते खलु? अत्र प्रायः द्वयोरपि प्रयोजनं न दृश्यते, किन्तु अन्यत्र क्वापि दृश्येत। यथा न अत्रैव पश्यामः। यथा द्विवचने अत उपधायाः इति न भवेत्, तत्र अत उपधायाः इति नास्ति। तस्मात् अत आदेः इति यदि न स्यात् तर्हि अनिष्टं रूपं स्यात्। पश्यामः। अद अतुस् अ अद अतुस् अधुना अत उपधायाः इति नास्ति। यदि अत आदेः इति नास्ति तर्हि किं भवेत्? अतो गुणे इति एकः ह्रस्वः अकारः स्यात्, तदा अदतुः इति अनिष्टं रूपं स्यात्। किन्तु अस्माभिः अदतुः इति रूपं न इष्टम्, आदतुः इति रूपम् इष्टम् अस्मा। अत आदेः अभ्यासस्य आदेः अतः दीर्घः भवेत्। अद अतुस् सवर्णदीर्घः आदतुः इति भवेत्। यदि अयं सूत्रमिदं नास्ति चेत् किं भवेत्? अदतुः इति अनिष्टं रूपं स्यात्। इति उस् अदुः आदुः आद आदतुः आदुः
तत्रापि दीर्घं भवेत्। आद आदतुः आदुः मध्यमपुरुष किं भवेत्, थल् थलि इट् भवेद्वा न वा इति विचार्यते चेत् भवति, न लिटि इट् भवेद्वा न वा, धातुः अदधातुः अनुदात्तः, अदधातोः स्वरः अनुदात्तः, तस्मादेका च उपदेशे अनुदात्तादिति इट् न भवेत्, किन्तु लिटि क्रादिनियमात् इट् भवेत्। थलि किं भवेत् इति चेत् तासि अयम् अनिट्, अदधातुः तासि अनिट्, तासि अनिट्वात् पाणिनिमतेन थलि अपि अनिट् भवेत् उपदेशे अत्वतः इति, भारद्वाजमतेन इट् भवेत्, पाणिनिमतेन अनिट् भवेत्, तस्मात् रूपद्वयं स्यात्, रूपद्वयं प्राप्तं, किन्तु अस्य अदधातोः थलि नित्यम् इट् इष्टः। तस्मै सूत्रं किञ्चिदन्यद्वर्तते, इट् अत्यर्थिव्ययतीनाम् इति, इट् अति अर्ति व्ययतीनाम्, इडत्यर्तिव्ययतीनाम्, अत्र षष्ठ्यन्तं वर्तते, अत्ति अर्ति व्ययतीनाम् इति षष्ठ्यन्तं वर्तते, किन्तु इदं षष्ठ्यन्तं पञ्चम्यन्ततया विपरिणमनीयम् इति अदधातुः इक् निर्देशः। अर्ति इति ऋ धातुः, ऋ गतौ इति धातुः इक् निर्देशः। व्ययति इति व्येण्यधातुः, व्येण्यधातुः इक् निर्देशः। षष्ठ्यन्तं पदं पञ्चम्यन्ततया विपरिणम्यते, तत् किमर्थम् इति चेत् इट् कदा कुत्र भवेत्, कस्य इट् भवेत्, धातोः इट् न भवेत्, धातोः अवयवः इट् न भवेत्, प्रत्ययस्य अवयवः भवेत्, तस्मादत्र पञ्चम्यन्तम् अपेक्षितम्। अत्ति अर्ति व्ययतिभ्यः पञ्चम्यन्तं, तत्र अनुवृत्तिः किं, थलि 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 इत्यस्य थलः इति षष्ठ्यन्ततया विपरिणामः, थलि इत्यस्य थलः इट्, अत्यर्तिव्ययतिभ्यः परस्य थलः अवयवः इट् आगमः, अत्र थलि इट् आगमः प्राप्तः। इदं सूत्रं विनापि इट् आगमः प्राप्तः, कथं प्राप्तः, भारद्वाजनियमेन प्राप्तः, किन्तु
तत्र विकल्पः वर्तते तस्य विकल्पस्य निवृत्त्यर्थं पुनरपि इडागमः विधीयते तस्मात् अत्र कौमुदीकाराः वदन्ति नित्यम् इति नित्यं नाम किं विकल्पेन न भवति इत्यर्थः अत्र विकल्पः नास्ति इत्यर्थः नित्यं इति भवति नित्यत्वार्थं विधीयते इड्विधानम् अन्यथा तु विकल्पेन इत्तु अन्यथापि प्राप्तः एव इडत्यर्थिव्ययतीनां अद् ऋ व्येञ् एभ्यः थलः नित्यम् इट् स्यात् अत्र विच्छेदः कथं करणीयः इति अवगन्तव्यम् स्थलः इति न एभ्यः स्थलः एभ्यः थलः अद् ऋ व्येञ् एभ्यः थलः नित्यम् इट् स्यात् इति विच्छिद्य सकृद्वा द्विः वा त्रिः वा पठनीयं परं सर्वं मिलित्वा मेलयित्वा पठनीयम् अदर्व्येन् एभ्यस्थलो नित्यमिट् स्यात् एवं पठनीयम् आदिथ इति भवेत् नित्यम् इट् आदिथ इति स्यात् आदिथ आदथुः आद आद तत्र आद इति एकमेव रूपं स्यात् उत्तमपुरुषे यद्यपि तत्र प्रक्रिया द्विविधा वर्तते एकस्मिन् वृद्धिः नास्ति अन्यस्मिन् वृद्धिः वर्तते नदुत्तमो वा इति किन्तु रूपे भेदः न स्यात् अवगम्यते खलु रूपे भेदः न स्यात् तत्र तत् कथमिति चेत् अत्र नदुत्तमो वा इति णित्वविकल्पः वर्तते अद् नल् नलुत्तमो वा इति णित्वविकल्पः तस्मात् अ अद् नल् एकस्मिन् पक्षे णित्वपक्षे वृद्धिर्भवेत् अ आद् अ अत्र दीर्घः अत आदेः इति दीर्घः अ आद् अ सवर्णदीर्घः आद एवं भवेत् अन्यस्मिन् पक्षे अ अत्र वृद्धिः नास्ति अद् अ दीर्घः अस्य अत आदेः इति दीर्घः अद् अ अत्र सवर्णदीर्घो भवेत् आद आद रूपे भेदः नास्ति किन्तु प्रक्रियायां भेदः वर्तते आद आदिव आदिम एवं लिटिरूपाणि स्युः नृत्तावसाने नटराजराजो ननादढक्कां नव पञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।